शिवपंचाक्षरन स्तोत्र जन्म घोर मृत्युघोरदुक्ख हारिणे नम शिवाय धारिणे नम शिवाय कारिणे नम शिवाय सन्मनोगताय काम वैरिणे नम शिवाय यक्षराजबन्धवेदयालवे नमः शिवाय दक्षपाणिशोभिकाञ्चनालवे नमः शिवाय पक्षिराजवाहर्च नमः शिवाय अक्षिफालवेद नमः शिवाय दक्षहस्त्य तनिष्टजातवेदसे नमः शिवाय अक्षरात्मने नमद्भिडौ जसे नमः शिवाय दीक्षितप्रकाशितात्मतेजसे नमः शिवाय उक्षराजवाहते सताङ्गते नमः शिवाय राजताचलेन्द्रसानुवासिने नमः शिवाय राजमाननित्यमन्दहासिने नमः शिवाय राजकोरकावतं सभाषिणे नमः शिवाय राजराजमित्रताप्रकाशिने नमः शिवाय दीनमानवालिकामधेनवे नमः शिवाय सूनबाणदाहकृत्कृशानवे नमः शिवाय स्वानुरागभक्तरत्नसानवे नमः शिवाय दानवान्धकारचण्डभानवे नमः शिवाय सर्वमङ्गलाकुचाग्रशायिने नमः शिवाय सर्वदेवतागणातिशायिने नमः शिवाय पूर्वदेवनाशसंविधायिने नमः शिवाय सर्वमन्मनोजभङ्गधायिने नमः शिवाय स्तोकभक्तितोऽपि भक्तपोषिणे नमः शिवाय